ఓం శ్రీ హరయే నమః. అత శ్రీమన్నారాయణీయే షోడశం దశకం నరనారాయణావతారः దక్షయాగవర్ణనం. దక్షో విరించతనయోऽथ మనోస్తనూజాం లబ్ధ్వా ప్రసూతిమిహ షోడశ చాపకన్యాः. ధర్మే త్రయోదశ దదౌ పితృషు స్వధాం చ స్వాహాం హవిర్భుజి సతీం గిరిశే త్వదంశే. మూర్తిర్హి ధర్మగృహిణీ సుషువే భవంతం నారాయణం నరసఖం महितानुभावं. यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुः नुनुवुः सुरौघाः. दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपःसमराभिलव्यैः. पर्यायनिर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम्. अन्वाचरन् उपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः. शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारं. कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैः विकसद्विलासैः. विध्यन्मुहुर्मुहुरकम्पम् उदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा. भीत्यालमङ्गजवसन्त सुराङ्गनावः मन्मानसं त्विह जुषध्वम् इति ब्रुवाणः. त्वं विस्मयेन परितः स्तुवतामथैषां प्रादर्शयस्व परिचारक कातराक्षीः. सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः. दत्तां त्वया च जगृहुस्त्रपयैव सर्व स्वर्वासि गर्वशमनीं पुनरुर्वशीं तां. दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात्. एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव. दक्षस्तु धातुरतिलालनया रजोन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत्. येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत्. क्रुद्धेश मर्दितमखः स तु कृत्तशीर्षः देवप्रसादित हरादथ लब्धजीवः. त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश. ओं श्री हरये नमः. अथ श्रीमन्नारायणीये षोडशं दशकं समाप्तम्.